अथ श्रीशिवप्रदोषे स्तोत्रम् जय देव जगन्नाथ जय शङ्कर शाश्वत जय शर्वशुराध्यक्ष जय सर्वसुरार्चित जय शर्वगुणातीत जय शर्ववरप्रद जय नित्यनिराधार जय विश्वम्भराव्यय जय विश्वैकवन्देश जय नागेन्द्रभूषण जय गौरिपते शम्भो जय चन्द्रार्धशेखर जय कोट्यर्कशङ्कास जयानन्द जय भद्रविरूपाक्ष जयाचिन्त्य निरञ्जन जय नाथ जय भक्तार्तिभञ्जन जय दुस्तर संसार सागरोत्तारण प्रभो प्रसीद मे महादेव संसारार्तस्य छिद्यतः शर्वपापक्षयं कृत्वा रक्ष मां परमेश्वर महादारिद्र्यमग्नस्य महापापः तस्य च महाशोकनिविष्टस्य महारोगातुरस्य च ऋणभारपरीतस्य दह्यमानस्य कामिभः ग्रहैः पीड्यमानस्य प्रसीद मम शङ्कर दरिद्रः प्रार्थयेद्देवम् प्रदोषे गिरिजापतिम् अर्थाढ्यो वाथ राजा वा प्रार्थयेदेवमीश्वरं दीर्घमायुः सदारोग्यं कोशवृद्धिर्बलोन्नतिः ममस्तु नित्यमानन्दः प्रसादात् तव शङ्कर सत्रवः संक्षयं यान्तु प्रसीदन्तु मम प्रजाः नश्यन्तु दस्यवो राष्ट्रे जनाः सन्तु निरापदः दुर्भिक्षमारिशन्तापाः शमं यान्तु महीतले सर्वसस्य समृद्धिश्च भूयात् सुखमया दिशः एवमाराधयेद्देवं पूजान्ते गिरिजापतिं ब्राह्मणान् भोजयेत् पश्चात् दक्षिणाभिश्च पूजयेत् सर्वपापक्षयकरी शर्वरोगनिवारिणी शिवपूजा मया ख्याता शर्वाभीष्टफलप्रदा जय देव जगन्नाथ जय शङ्कर शाश्वत जय शर्वशुराध्यक्ष जय सर्वसुरार्चित जय शर्व जय शर्व जय नित्यनिराधार जय विश्वम्भराव्यय जय विश्वैकवन्देश जय नागेन्द्र जय, जय, जय गौरिपते शम्भो जय चन्द्रार्धशेखर जय कोट्यर्कशङ्कास जयानन्दगुणाश्रय जय भद्रविरूपाक्ष जयाचिन्त्य निरञ्जन जय नाथकृपासिन्धो जय भक्तार्तिभञ्जन जय दुस्तर संसार सागरोत्तारणप्रभो प्रसीद मे महादेव संसारार्तस्य छिद्यतः शर्वपापक्षयं कृत्वा रक्ष मां परमेश्वर महादारिद्र्यमग्नस्य महापापहतस्य च महाशोकनिविष्टस्य महारोगातुरस्य च ऋणभारपरीतस्य दह्यमानस्य कामिभः ग्रहैः पीड्यमानस्य रसीदममशङ्कर दरिद्रः प्रार्थये देवं प्रदोषे गिरिजापतिं अर्थाढ्यो वाथ राजा वा प्रार्थयेद्देवमीश्वरं दीर्घमायुः सदारोग्यं कोशवृद्धिर्बलोन्नतिः ममस्तु नित्यमानन्दः प्रसादात् तव शङ्कर सत्रवः संक्षयं यान्तु प्रसीदन्तु मम प्रजाः नस्यन्तु दस्यवो राष्ट्रे जनाः सन्तु निरापदः दुर्भिक्षमारिशन्तापाः शमं यान्तु महीतले सर्वसस्य समृद्धिश्च भूयात् सुखमया दिशः एवमाराधयेद्देवं पूजान्ते गिरिजापतिं ब्राह्मणान् भोजयेत् पश्चात् दक्षिणाभिश्च पूजयेत् सर्वपापक्षयकरी शर्वरोगनिवारिणी शिवपूजा मया ख्याता शर्वाभीष्टफलप्रदा जय देव जगन्नाथ जय शङ्कर शाश्वत जय शर्वशुराध्यक्ष जय सर्वसुरार्चित जय शर्वगुणातीत जय शर्ववरप्रदा जय नित्यनिराधार जय विश्वम्भराव्यय जय विश्वैकवन्देश जय नागेन्द्रभूषण जय गौरीपते शम्भो जय चन्द्रार्धशेखर जय कोट्यर्कशङ्कास जयानन्तगुणाश्रय जय भद्रविरूपाक्ष जयाचिन्त्य निरञ्जन जय नाथ कृपासिन्धो जय भक्तार्तिभञ्जन जय दुस्तर संसार सागरोत्तारणप्रभो प्रसीद मे महादेव संसारार्तस्य छिद्यतः शर्वपापक्षयं कृत्वा रक्ष मां परमेश्वर महादारिद्र्यमग्नस्य महापापः तस्य च महाशोकनिविष्टस्य महारोगातुरस्य च ऋणभारपरीतस्य दह्यमानस्य कामिभः ग्रहैः पीड्यमानस्य प्रसीद मम शङ्कर दरिद्रः प्रार्थये देवं प्रदोषे गिरिजापतिम् अर्थाढ्यो वाथ राजा वा प्रार्थयेद्देवमीश्वरं दीर्घमायुः सदारोग्यं कोशवृद्धिर्बलोन्नतिः ममस्तु नित्यमानन्दः प्रसादात् तव शङ्कर सत्रवः संक्षयं यान्तु प्रसीदन्तु मम प्रजाः नस्यन्तु दस्यवो राष्ट्रे जनाः सन्तु निरापदः दुर्भिक्षमारिशन्तापाः शमं यान्तु महीतले सर्वसस्य समृद्धिश्च भूयात् सुखमया दिशः एवमाराधयेद्देवं पूजान्ते गिरिजापतिं ब्राह्मणान् भोजयेत् पश्चात् दक्षिणाभिश्च पूजयेत् सर्वपापक्षयकरी शर्वरोगनिवारिणी शिवपूजा मया ख्याता शर्वाभीष्टफलप्रदा इति श्रीशिवप्रदोषैस्तोत्रं सम्पूर्णम्